ಮಮ ಮ್ಯೂಟ್ ಮಾಡಿದೀರಾ ಮಮ? ಮ್ಯೂಟ್ ಆಗಿದೆ. ವೇದಾಂತಾಚಾರ್ಯವರ್ಯೋ ಮೇ ಸನ್ನಿಧತ್ತಾಂ ಸದಾ ಹೃದಿ. ತಿಳಿಸದಲ್ಲ ಇವಾಗ ಕೇಳುತ್ತೆ ಮಮ. ಪಾದಕ ಸಹಸ್ರಂ ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದಕಾಭ್ಯಾಂ ನಮಃ. 501ರಿಂದ ಜೊತೆನಲ್ಲಿ ಹೇಳುವಂತದ್ದು. ಆಮೇಲೆ ಮುಂದಕ್ಕೆ ಹೋಗೋಣ. ರತ್ನ ಸಾಮಾನ್ಯ ಪದ್ಧತಿ. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದಕಾಭ್ಯಾಂ ನಮಃ. ತ್ರಾಸಾತ್ ಸ್ವಯಂ ಪ್ರಣಮತಾಂ ಧನುಜೇಶ್ವರಾಣಾಂ ಸಂಖ್ಯೇವಲೂನ ಶಿರಸಾಮಪಿ ಮೌಲಿರತ್ನೈಃ ಆಯೋಜಯತ್ಯನುಕಲಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ ಸೈರಂಧಿಕೇವ ಮುರವೈರಿ ಕೃಪಾನಧಾರ ಆಸ್ಕಂದನಾನಿ ವಿಬುಧೇಂದ್ರ ಶಿಖಾಮಣೀನಾಂ ಮಾಮಾಶ್ರಿತ್ಯಾನ್ ಆಶ್ರಿತಾನ್ಯಸುರ सूदन पादरक्षे त्वं आश्रितानि असुर सूदन पादरक्षे त्वाम् आश्रितान्यसुर सूदन पादरक्षे रत्नानि ते स्तुति सुवर्ण परीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनां पादावनि प्रणयिनां प्रतिपादितार्थाम् पीडा सरोजमिव शौरि पदं वहन्ति प्रत्युत्तर प्रतिपन्न शोभां एन्न சொல்லுங்க 555 ಕಂದ 503ನೇ ಪದ್ಯ. प्रत्युक्तरत्ननिकर प्रतिपन्न शोभां पश्यामि रोहणगिरेरधिदेवतां त्वां यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां विदत्ते चक्रादिदैवतशिखामणिरज्यमानैः तामेव ते प्रकटयन्ति पदैरभिख्याम् रत्नाङ्कुरैरविरला मणिपादरक्षे पाकोन्मुखैः परिगता पुरुषार्थसस्यैः देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वम् निर्धूतमोहतिमिरास्तव रत्नदीपैः विविश्यमानविभवं नदराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमर्थम् पादावनि त्वयि निवेशितभावबन्धाः रत्नोपलप्रकरसम्भवयेष दूरात् रङ्गाधिराजचरणावनितावतीनाः आर्द्रापराधपरिखिन्नधियां प्रजानाः आश्वासनात् इव भाति करप्रसारः व्यामुह्यतो विषयि बालमृगान् मदीयान् संसारघर्मजनितासु मरीचिकासु आदावनि प्रगुणरत्नमरीचिजालैः आकृष्य विष्टमय केशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परिरक्ष्यमाणाः आत्मीयरश्मिगुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्रा नीवीमवैमि भवतीं निगमान्तवाचाम् रामस्य रङ्गवसतेश्चरणानुषङ्गात् काष्ठां गतां परमपावनतां दधाना पादावनि प्रचुररत्नशिलानिबद्धा संसारसन्तरणसेतुरसि प्रजानां दिविषन्मकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिविरङ्गपतेर्महोत्सवार्थम् वितता वन्दनमालिकेव भाति प्रभवन्ति दवीयसां स्वभावात् नवरत्नानि मुकुन्द पादरक्षे
अयसामिव हन्तलोहकान्ताः कठिनानां मनसां विकर्षणाय परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्याः परिपुष्यसि रत्नदामभिस्वैः अनसूयेव मनोज्ञमङ्गरागम् तव रत्नकरार्पितं नवीनं परिगृह्य स्थिरमंशुकं मनोज्ञं जरदंशुकवत् सुखेन देहं कदिनः केशवपादुके त्यजन्ति अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यम् निजरत्नकराञ्चलैर्मदीयान् अपराधान् अवधूय दत्तसाम्या रमया सहितस्य रङ्गभर्तुः पदयोरर्पय पादुके स्वयं माम् रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविहङ्गहारिणी मागुरेव वितता विराजसे मानसाम्बुजविकासहेतुभिः सेविता मणिगणैः प्रभाकरैः पादुके वहसि सद्भिराश्रिताः देवि विष्णुपदसम्पदं नमाम् अधिशयितफणीश्वरस्य शौरेः स्वयमधिरूढपदोपधानपार्श्वा मणिवलयजुषाकरेण मन्दं स्पृशसि पदामनि पादयोर्युगं तत् भवत्यन्ते त्वां प्रणतस्य जन्तोः तदोकोग्रज्वलनं त्वत्प्रकाशैः यतो नाड्या मध्यमया विनिर्यन् गतिविन्देत्येषवपादरक्षे अशिथिलपरिणद्धा रश्मिजालैर्मणीनां दुरधिगमतमं नः पारमारोपयन्ति दुरधिगमतमं नः पारमारोपयन्ति नः पारमारोपयन्ति सन्धियात्र कमलनयनमाद्यं कर्णधारं दधान भवसि भवपयोदेः पादुके पोतपात्री मणिकिरणगणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्यां हरति चरणरक्षे भक्तिपाशावरुद्धं हृदय हरिणयूथं प्राणिनां रङ्गनाथ परिचितपदमूला पादुके रङ्गिणस्त्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि भवति वृषमधस्तात् तेजसा भव्यभूम्ना शलभितदुरितानां तावकानां मणीनाम् कल्पश्रेणीदिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन स्त्यानालोकैस्तव मणिगणैर्वासगेह प्रदीपाः सम्पद्यन्ते सह कमलया जागरूकस्य यूनः श्रीरङ्गेन्दोश्चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयि मखभुजामानतान् मौलिभागान् तेषां चूडामणिभिरनगैस्तावकानां मणीनां केशा केशि प्रभवति मिथस्त्रास क्लेशोज्झितानाम् त्वद्रत्नोपलरश्मिपञ्जरतनुत्राणं स्थिरं बिभ्रतः मातर्माधव पादुकेन तु पुनर्हस्तैः स्पृशन्त्याकुलैः दूरोत्सिक्तदुराढ्यजिह्मगबिलद्वाः पालकोपानला ज्वालामित्रकठोरभेत्रलतिका
दत्तार्द्रचन्द्रं वपुः संवर्तोदित सूर्यकोटिसदृशीं रङ्गेशपादावनी प्रस्तौषी प्रतियत्नरत्ननिकरज्योतिश्छटामुद्भटाम् तन्मन्ये त्वदनन्यसूरिपरिषन्मध्ये निवेशायनः तादृग्वासरसेऽपि भेत्तुमचिरादस्माकमन्धं तमः सलीलं विन्यस्य त्वयि चरणरक्षे निजपदम् यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशासौधान् अष्टौ जनयसि तदा निर्भरमिलन् मणिच्छाया माया घनघटितकेतुं व्यतिकरान् महार्गैराश्लिष्टां मणिभिरवधूतद्युमणिभिः कथञ्चित् क्षेत्रज्ञैरधिगतपदाम् अम्ब भवतीम् मुकुन्देन त्रातुम् पदकमलमूले विनिहिताम् निराबाधां मन्ये निधिमनघवाचां निरवधिम् आपत्रयं निरुन्धे पचति कषायान् विशोयति पङ्कम् तेजस्त्रितयमिदं ते शङ्के रङ्गे पादुके श्रीरङ्गनाथ दिव्यमणि पादुकाभ्यां नमः इति रत्न सामान्य पद्धतिः श्रीरङ्गनाथ चरणारविन्दयोः समर्पयामि। अथ षोडश बहुरत्न पद्धति ಎರಡೆರಡು ಲೈನ್ ಹೇಳುವಂತದ್ದು मुखबाहूरुपादेभ्यो वर्णान् स्पृष्टवतः प्रभोः प्रपद्ये पादुकां रत्नैः व्यक्तवर्णं व्यवस्थितिम् मुखबाहोरुपादेभ्यो वर्णान् सृष्टवतः प्रभोः प्रपद्ये पादुकां रत्नैः व्यक्तवर्णव्यवस्थितिम् मुखबारूहुपादेभ्यो वर्णान् सृष्टवतः प्रभोः प्रपद्ये पादुकां रत्नैः व्यक्तवर्णव्यवस्थितिम् मणिभिः सितरक्तपीतकृष्णैः भवती काञ्चन पादुके विचित्रा मणिभिः सितरक्तपीतकृष्णैः भवती काञ्चन पादुके विचित्रा मणिभिः स्थितरक्तपीतकृष्णैः भवती काञ्चन पादुके विचित्रा युगभेदविकल्पितं मुरारेः युगपद्दर्शयतीव वर्णभेदम् युगभेदविकल्पितं मुरारेः युगपद्धर्शयतीव वर्णभेदम् युगभेदविकल्पितं मुरारेः युगपद्दर्शयतीव वर्णभेदम् नवरत्नविचित्रिता मुरारेः पदयोस्त्वं मणिपादुके विभासि नवरत्नविचित्रिता मुरारेः पदयोस्त्वं मणिपादुके विभासि नवरत्नविचित्रिता मुरारेः पदयोस्त्वं मणिपादुके विभासि नवखण्डवती वसुन्धरेव प्रणयाज्जन्मपदं समाश्रयन्ती नवखण्डवते वसुन्धरेव प्रणयाज्जन्मपदं समाश्रयन्ती नवखण्डवती वसुन्धरेव प्रणयाज्जन्मपदं समाश्रयन्ती प्रणयाते प्लस जन्म जावत् बरुत्ते सहसा विनिवेद्य सापराधान् त्वदधीनः स्वपदे मुकुन्द पादे सहसा विनिवेद्य सापराधान् त्वदधीनः स्वपदे मुकुन्दपादे सहसा विनिवेद्य सापराधान् त्वदधीनस्वपदे मुकुन्दपादे अरुणोपलसक्तमौक्तिकश्रीः स्मयमानेव विभासि पादुके त्वम् अरुणोपलसक्तमौक्तिकश्रीः स्मयमानेव विभासि पादुके त्वम् अरुणोपलसक्तमौक्तिकश्रीः स्मयमानेव विभासि पादुके त्वम् बहुरत्नसमुद्भवं मयूखम्
तव मन्ये मणिपादुके मुरारेः बहुरत्नसमुद्भवं मयूखम् तव मन्ये मणिपादुके मुरारेः बहुरत्नसमुद्भवं मयूखं तव मन्ये मणिपादुके मुरारेः चरणोपगतं मयूरपिञ्छम् मकुटारोहणसाहसं प्रमार्ष्टुम् चरणोपगतं मयूरपिञ्छम् मकुटारोहणसाहसं प्रमार्ष्टुम् चरणोपगतं मयूरपिञ्छं मुकुटारोहणसाहसं प्रमार्ष्टुम् प्रभया हरिनीलमौक्तिकानां विकसन्त्या दिशसीव पादुके त्वम् प्रभया हरिनीलमौक्तिकानां विकसन्त्या दिशसीव पादुके त्वम् प्रभया हरिनीलमौक्तिकानां विकसन्त्यादिशसीव पादुके त्वम् मधुभिच्चरणारविन्दलक्ष्म्याः सजमिन्दीवरपुण्डरीकबद्धाम् मधुभिच्चरणारविन्दलक्ष्म्याः सजमिन्दीवरपुण्डरीकबद्धाम् मधुभिच्चरणारविन्दलक्ष्म्याः स्रजमिन्दीवरपुण्डरीकबद्धाम् ಇಲ್ಲಿ ಲಕ್ಷ್ಮ್ಯಾಹ ಚರಣಾರವಿಂದಗಳ ಲಕ್ಷ್ಮಿಗೆ ಕನ್ನ ಇದ್ದಿಲೆ ಮತ್ತು ಬಿಳಿದಾವರಿಗಳಿಂದ ಕಟ್ಟಿದ ಮಾಲೆಯನ್ನ ಅರ್ಪಿಸುವಂತೆ ಕಾಣ್ತಾ ಇದೆ ಅಂತ. ಲಕ್ಷ್ಯಾಹ ಇನ್ನೊಂದು ಕಡೆ ಬರುತ್ತೆ. ಇದು ಲಕ್ಷ್ಮ್ಯಾಹ ತವ ಮಾಧವ ಪಾದುಕೆ ಮಣೀನಾಂ ಪ್ರಭಯಾ ದೇವಿ ಸಿತಾ ಸಿತಾರುಣಾನಾಂ तव माधव पादुके मणीनां प्रभया देवी सिता सितारुणानाम् तव माधव पादुके मणीनां प्रभया देवि सिता सितारुणानाम् ವಹತೆ ಗಿರಿಶಸ್ಯ ಮೌಲಿಗಂಗಾ ಕುಮುದೇಂದೀವರ ಪದ್ಮಕಾನನಾನಿ वहते गिरिशस्य मौलिगङ्गा कुमुदेन्दीवर पद्मकाननानि वहते गिरिशस्य मौलिगङ्गा कुमुदेन्दीवर पद्मकाननानि पृथग्विधानां द्युतिभिर्मणीनां वां पादुके लोहितशुक्लकृष्णाम् पृथग्विधानां जुतभिर्मणीनां वां पादुके लोहितशुक्लकृष्णाम् पृथग्विधानां द्युतिभिर्मणीनां त्वां पादुके लोहितशुक्लकृष्णाम् विहारहेतोरिहरङ्गभर्तुः पादानुशक्तां प्रकृतिं प्रतीमः विहारहेतोरिहरङ्गभर्तुः पादानुशक्तां प्रकृतिं प्रतीमः विहारहेतोरिहरङ्गभर्तुः पादानुशक्तां प्रकृतिं प्रतीमः कमालनीलद्युतिमिन्द्रनीलैः मुक्तानुविद्धां मणिपादुके त्वाम् कमालनीलद्युतिमिन्द्रनीलैः मुक्तानुविद्धां मणिपादुके त्वाम् कमालनीलद्युतिमिन्द्रनीलैः मुक्तानुविद्धां मणिपादुके त्वाम् अवैमिरङ्गेश्वरकान्तिसिन्धोः वेलामविश्रान्तगतागतार्हाम् अवैमिरङ्गेश्वरकान्तिसिन्धोः गतागतार्हाम् अवैमिरङ्गेश्वरकान्तिसिन्धोः वेलामविश्रान्तगतागतार्हाम् अवैमिरङ्गेश्वरपादुकाभ्याम् अकालकाल्यं विभवं विधातुम् अवैमिरङ्गेश्वरपादुकाभ्याम् अकालकाल्यं विभवं विधातुम् अवैमिरङ्गेश्वरपादुकाभ्याम् अकालकाल्यं विभवं विधातुम् वज्रेन्द्रनीलं व्यपदेशदृश्यम् बन्दीकृतं नूनमः स्त्रियामम् वज्रेन्द्रनीलौ व्यपदेशदृश्यम् बन्दीकृतं नो नमः स्त्रियामम्
वज्रेन्द्रनीलव्यपदेशदृश्यम् बन्दीकृतं नूनमः स्त्रियामम् पदस्य गोत्री भवती मुरारेः मणिस्पृशा मौक्तिकरत्नभासा पदस्य गोत्री भवती मुरारेः मणिस्पृशा मौक्तिकरत्नभासा पदस्य गोप्त्री भवती मुरारेः मणिस्पृशा मौक्तिकरत्नभासा अन्तर्दृशं साञ्जनया मुनीनः अनक्तिकर्पूरशलाकयेव अन्तर्दृशं साञ्जनया मुनीनाम् अनक्तिकर्पूरशलाकयेव अन्तर्दृशं साञ्जनया मुनीनाम् अनक्तिकर्पूरशलाकयेव मुक्तामयूखप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजानैः मुक्तामयूखप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजालैः मुक्तामयूखप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजादैः मान्या मुरारेर्मणिपादुके त्वं विहारयुक्ता विजयं वृणोषि मान्या मुरारेर्मणिपादुके त्वम् विहारयुक्ता विजयं वृणोषि मान्या मुरारेर्मणिपादुके त्वं विहारयुक्ता विजयं वृणोषि विचित्रवर्णा मणिपादुके त्वां छन्दोमयीं सामनिबद्धगीतिम् विचित्रवर्णां मणिपादुके त्वाम् छन्दोमयीं सामनिबद्धगीतिम् विचित्रवर्णां मणिपादुके त्वां छन्दोमयीं सामनिबद्धगीतिम् मुनीन्द्रजुष्टां द्विपदां मुरारेः प्रत्यायिकां काञ्चिदृशं प्रतीमः मुनीन्द्रदृष्टां द्विपदां मुरारेः प्रत्यायिकां काचिदृचं प्रतीमः मुनीन्द्रजुष्टां द्विपदां मुरारेः प्रत्यायिकां काञ्चिदृचं प्रतीमः प्रसेदुषी गोत्रभिदः प्रणामैः कृष्णासिरङ्गेश्वरपादुके त्वम् रसेदुषी गोत्रभिदः प्रणामैः कृष्णासिरङ्गेश्वरपादुके त्वम् प्रसेदुषी गोत्रभिदः प्रणामैः पुष्णासि रङ्गेश्वरपादुके त्वम् मुनिप्रभा संवलनापदेशात् प्रायस्तदर्हाणि शरासनानि मणिप्रभा संवदनापदेशात् प्रायस्तदर्हाणि शरासनानि मणिप्रभा संवलनापदेशात् प्रायस्तदर्हाणि शरासनानि शोणाश्मनां तव हरिन्मणिरश्मिभिन्नम् बालातपं बलिविमर्दनपादरक्षे शोणाश्मनां तव हरिन्मणिरश्मिभिन्नम् बालातपं बलिविमर्दनपादरक्ष्ये शोणाश्मनां तव हरिन्मणिरश्मिभिन्नम् बालातपं बलिविमर्दनपादरक्षे श्यामीकृतं शुकशकुन्तगणप्रवेशात् शङ्के सतां किमपि शालिवनं विपक्वम् श्यामीकृतं शुकशुकुन्तशकुन्तगणप्रवेशात् शङ्के सतां किमपि शालिवनं विपक्वम् श्यामीकृतं शुकशकुन्तगणप्रवेशात् शङ्के सतां किमपि शालिवनं विपक्वम् सम्भिद्यमानमणिविद्रुममौक्तिकश्रीः सैरन्ध्रिकेव भवती मणिपादरक्षे सम्भिद्यमानमणिविद्रुममौक्तिकश्रीः सैरन्ध्रिकेव भवति मणिपादरक्ष्ये
సంభిద్యమాన మణివిద్రుమమౌక్తికశ్రీః సైరంధ్రికేవ భవతి మణిపాదరక్షే स्तौति रङ्गनृपतेश्चरणारविन्दे कस्तूरिकाघसृणचन्दनपङ्कचर्चाम् कस्तौति गङ्गनृपतेश्चरणारविन्दे कस्तूरिकाघृसृणचन्दनपङ्कचर्चाम् प्रस्तौति रङ्गनृपतेश्चरणारविन्दे कस्तूरिकाघसृणचन्दनपङ्कचर्चाम् आतन्वतीम् असुरमर्दनपादरक्षे शुद्धान्तपक्ष्मलदृशाम् मदनेन्द्रजालम् आतन्वतीम् असुरमर्दनपादरक्ष्ये शुद्धान्तपक्ष्मलदृशाम् मदनेन्द्रजालम् आतन्वतीमसुरमर्दनपादरक्षे शुद्धान्तपक्ष्मलदृशाम् मदनेन्द्रजालम् वैहारिकीम् विविधरत्नमयूखलक्ष्यात् मन्ये समुद्वहसि मोहनपिञ्चिकाम् त्वम् वैहारिकीम् विविधरत्नमयूखलक्ष्यात् मन्ये समुद्वहसि मोहनपिञ्चिकाम् त्वम् वैहारिकीम् विविधरत्नमयूखलक्ष्यात् मन्ये समुद्वहसि मोहनपिञ्चिकाम् त्वाम् रत्नैर्व्यवस्थितसितासितशोणवर्णैः आलोकवद्भिरजहच्छ्रुति सन्निकर्षैः रत्नैर्व्यवस्थितसितासितशोणवर्णैः आलोकवद्भिरजश्रुति सन्निकर्षैः रत्नैर्व्यवस्थितसितासितशोणवर्णैः आलोकवद्भिरजहच्छ्रुतिसन्निकर्षैः द्रष्टुम् मुकुन्दचरणावनिमेष दृश्यौ सन्दृश्यसे जननि संहृतनेत्रपङ्क्तिम् द्रष्टुम् मुकुन्दचरणान् निमेषदृश्यौ सन्दृश्यसे जननि सम्भृतनेत्रपङ्क्तिः द्रष्टुम् मुकुन्दचरणावनिमेषदृश्यौ सन्दृश्यसे जननि संहृतनेत्रपङ्क्तिः प्रारुद्मतान्तरितमौक्तिकपङ्क्तिलक्ष्यात् दूर्वा मधुकरचितम् दुरितोपशान्त्यै लक्ष्यात् दूर्वा मधुकरचितम् दुरितोपशान्त्यै कारुत्मतान्तरितमौक्तिकपङ्क्तिलक्ष्यात् दूर्वा मधुकरचितम् दुरितोपशान्त्यै मातः स्वयं वहसि मुग्धधियाम् प्रजानाः मङ्गल्यमाल्यमिव माधव पादुके त्वम् मातः स्वयं वहसि मुग्धधियाम् प्रजानाम् मङ्गल्यमाल्यमिव माधव पादुके त्वम् मातः स्वयं वहसि मुग्धधियाम् प्रजानाम् मङ्गल्यमाल्यमिव माधव पादुके त्वम् रङ्गाधिराजपदरक्षिणि राजते ते मौक्तिकविद्रुमश्रीः रङ्गाधिराजपदरक्षिणि राजते ते वज्रोपसङ्घटितमौक्तिकविद्रुमश्रीः रङ्गाधिराजपदरक्षिणि राजते ते वज्रोपसङ्घटितमौक्तिकविद्रुमश्रीः सक्ताचिरं मनसि संयमिनां निवासात् सूर्येन्दुवह्निमयमण्डलवासनेव सक्ताचिरं मनसि संयमिनां निवासात् सूर्येन्दुवह्निमयमण्डलवासनेव सक्ताचिरं मनसि संयमिनां निवासात् सूर्येन्दुवह्निमयमण्डलवासनेव आसक्तवासवशिला शकलास्त्वदीयाः पद्मासहाय पदरक्षिणि पद्मरागाः आसक्तवासवशिला शकलास्त्वदीयाः पद्मासहाय पदिरक्षिणि पद्मरागाः
आसक्तवासवशिलाशकलास्त्वदीयाः पद्मासहाय पदरक्षिणि पद्मरागाः प्रत्यक्षयन्ति कमपि भ्रमराभिलीनम् आधारविन्दमकरन्दरसप्रवाहम् प्रत्यक्षयन्ति कमपि भ्रमराभिलीनम् आधारविन्दमकरन्धरसप्रवाहम् प्रत्यक्षयन्ति कमपि भ्रमराभिलीनम् पादारविन्दमकरन्दरसप्रवाहम् अन्तःपुराणि समयेष्वभिगन्तुमेका रङ्गेषु ज्ञपयसीव पदावनि त्वम् अन्तःपुराणि समयेष्वभिगन्तुमेका रङ्गेषु ज्ञपयसीव पदावनि त्वम् अन्तःपुराणि समयेष्वभिगन्तुमेका रङ्गेषु तुर्ज्ञपयसीव पदावनि त्वम् मुक्तां सुजालमिलनादृचिरैः प्रवालैः बिम्बाधरं स्मितविशेषयुतं प्रियाणाम् मुक्तां शुजालमिलनादृचिरैः प्रवालैः बिम्बाधरं स्मितविशेषयुतं प्रियाणाम् मुक्तां शुचालमिलनादृचिरैः प्रवालैः बिम्बाधरं स्मितविशेषयुतं प्रियाणाम् लङ्गेश्वरस्य मृगयोश्चरणावसक्ताम् तक्षः कपीन्द्रमकुटेषु निवेशयोग्याम् रङ्गेश्वरस्य मृगयोश्चरणावसक्ताम् रक्षकपीन्द्रमकुटेषु निवेशयोग्याम् रङ्गेश्वरस्य मृगयोश्चरणावसक्ताम् रक्षः कपीन्द्रमकुटेषु निवेशयोग्याम् मन्ये पदावनि निबद्धविचित्ररत्नाम् मायामृगस्य रचितामिव चर्मणा त्वम् मन्ये पदावनि निबद्धविचित्ररत्नाम् मायामृगस्य रचितामिव चर्मणा त्वम् मन्ये पदावनि निबद्धविचित्ररत्नाम् मायामृगस्य रचितामिव चर्मणा त्वम् बध्नासि रङ्गपतिविभ्रमपादुके त्वम् मायाकिरातमकुटे नवबर्हमालाम् बध्नासि रङ्गपतिविभ्रमपादुके त्वम् मायाकिरातमकुटे नवबर्हमालाम् बध्नासि रङ्गपतिविभ्रमपादुके त्वम् मायाकिरातमकुटे नवबर्हमालाम् आकृष्टवासवधनुः अन्योन्यसङ्घटितकर्बुरितैर्मयूखैः आकृष्टवासवधनः शकलैर्मणीनाम् अन्योन्यसङ्घटितकर्बुरितैर्मयूखैः आकृष्टवासवधनुष्यकलैर्मणीनाम् अन्योन्यसङ्घटितकर्बुरितैर्मयूखैः अन्योन्यबन्धुरहरिन्मणिपद्मरागा रङ्गेश्वरस्य चरणावनिराजसे त्वम् अन्योन्यबन्धुरहरिन्मणिपद्मरागा रङ्गेश्वरस्य चरणावनिराजसे त्वम् अन्योन्यबन्धुरहरिन्मणिपद्मरागा रङ्गेश्वरस्य चरणावनिराजसे त्वम् आत्मोपमानविभवाच्चरितार्थयन्ती शैलात्मजा गिरिशयोरिव मूर्तिमेकाम् आत्मोपमानविभवाच्चरितार्थयन्ती शैलात्मजा गिरिशयोरिव मूर्तिमेकाम् आत्मोपमानविभवाच्चरितार्थयन्ती शैलात्मजा गिरिशयोरिव मूर्तिमेकाम् तापत्रयप्रशमनाय समाश्रितानाम् सन्दर्शितारुणसितासितरत्नपङ्क्तिः तापत्रयप्रशमनाय समाश्रितानाम् सन्धर्षितारुणसितासितरत्नपङ्क्तैः तापत्रयप्रशमनाय समाश्रितानाम् सन्दर्शितारुणसितासितरत्नपङ्क्तिः
ಪಂಕ್ತಿಃ ದೀರ್ಘ ಇಲ್ಲ, ಪಂಕ್ತಿಃ ಅಷ್ಟೇ ಜಗನ್ನಾಥ. पंक्तिः ಕೃಷ್ಣಾಸಿರಂಗಪತೇರ್ಮಣಿಪಾದುಕೆ ತ್ವಂ ಕಾಯಃ ಸರೋಜಕುಮುದೋತ್ಪಲಕಾನನಾನಿ. कृष्णासिनङ्गनृपतेर्मणिपादुके त्वम् राह्यः सरोजकुमुदोत्पलकाननानि पुष्णासिरङ्गर्पतेर्मणिपादुके त्वम् प्रायः सरोजकुमुदोत्पलकाननानि ದೇಹದ್ಯುತಿಂ ಪ್ರಕಟಯಂತಿ ಮಹೇಂದ್ರನೀಲಾಃ ಶೌರೇಃ ಪದಾಂಬುಜರುಚಿಂ ತವ ಪದ್ಮರಾಗಾಃ. देहद्युतिम् प्रकटयन्ति महेन्द्रनीलाः शौरे पदाम्बुजरुचिम् तव पद्मरागाः देहद्युतिम् प्रकटयन्ति महेन्द्रनीलाः शौरेः पदाम्बुजरुचिम् तव पद्मरागाः ಅನ್ಯೋನ್ಯಲಬ್ಧಪರಭಾಗತಯಾ ತ್ವಮೀಶಾ ಆಭಾತಿ ಕಾಂತಿರಪರಾ ಮಣಿಪಾದರಕ್ಷೇ. अन्योन्यलब्धपरभागतया त्वमीशाम् आभाति कान्तिरपरा मणिपादरक्ष्ये अन्योन्यलब्धपरभागतया त्वमीशाम् आभाति कान्तिरपरा मणिपादरक्षे आकीर्णमौक्तिकहरिन्मणिपद्मरागः अम्भोजलोचनपदावनि भावये त्वाम्. आकीर्णमौक्तिकहरिन्मणिपद्मरागाम् अम्भोजलोचनपदावनि भावये त्वाम् आकीर्णमौक्तिकहरिन्मणिपद्मरागाम् अम्भोजलोचनपदावनि भावये त्वाम् तत्पादविश्रमजुषां श्रुतिसुन्दरीणः वर्णोपधानमिव मौलिनिवेशयोग्यम्. तत्पादविश्रमजुषाम् श्रुतिसुन्दरीणाम् वर्णोपधानमिव मौलिनिवेशयोग्यम् त्वत्पादविश्रमजुषाम् श्रुतिसुन्दरीणाम् वर्णोपधानमिव मौलिनिवेशयोग्यम् आसन्नवासवशिलाः शकलास्त्वदीयाः पद्मेक्षणस्य पदरक्षिणि पद्मरागाः. आसन्नवासवशिला शकलास्त्वदीयाः पद्मेक्षणस्य पदरक्षिणि पद्मरागाः आसन्नवासवशिलाशकलास्त्वदीयाः पद्मेक्षणस्य पदरक्षिणि पद्मरागाः सम्भावयन्ति समये क्वचिदुष्णभानोः सद्यः प्रसूतयमुना सुभगामवस्थाम्. सम्भावयन्ति समये क्वचिदुष्णभानोः सद्यः प्रसूतयमुना सुभगामवस्थाम् सम्भावयन्ति समये क्वचिदुष्णभानोः सद्यः प्रसूतयमुना सुभगामवस्थाम् मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्ति दृढे परमपूरुषपादरक्षे. मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्ते दृढे परमपूरुषपादरक्षे मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्ति दृढे परमपूरुषपादरक्षे मन्ये समाश्रितजनस्य तवानुभावात् उन्मोचिते सुकृतदुष्कृतशङ्खले द्वे. मन्ये समाश्रितजनस्य तवानुभावात् उन्मोचिते सुकृतदुष्कृतशृङ्खले द्वे शृङ्खले मन्ये समाश्रितजनस्य तवानुभावात् उन्मोचिते सुकृतदुष्कृतशृङ्खले द्वे ಇಲ್ಲಿಗೆ 560 ಮುಂದಕ್ಕೆ ಹಾಫ್ ಸೆಂಟೆನ್ಸ್. ಮುಂದಿನ ಪಾಠ. ಉದ್ಗೀರ್ಣಗಾಢತಮಸೋ ಹರಿನೀಲಭಂಗಾಃ उद्गीर्णगाढतमसो हरिनीलभङ्गाः उद्गीर्णगाढतमसो हरिनीलभङ्गाः धाराविशेषरुचिराणि च मौक्तिकानि ताराविशेषरुचिराणि च मौक्तिकानि
आराविशेषरुचिराणि च मौक्तिकानि त्वत्सङ्गमात् सरसिजे क्षणपादरक्षे त्वत्सङ्गमाचर्षिजे क्षणपादरक्ष्ये त्वत्सङ्गमात् सरसिजे क्षणपादरक्षे संयोजयन्ति निशया भवमौलिचन्द्रम् संयोजयन्ति निशया भवमौलिचन्द्रम् संयोजयन्ति निशया भवमौलिचन्द्रम् विष्णोः पदेन घटिता मणिपादुके त्वम् विष्णोः पदेन घटिता मणिपादुके त्वम् विष्णोः पदेन घटिता मणिपादुके त्वम् व्यक्तेन्द्रनीलरुचिरुज्ज्वलमौक्तिकश्रीः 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 कालेषु दीव्यसि मरुद्भिरुदीर्यमाणा कालेषु दिव्यसि मरुद्भिरुदीर्यमाणा कालेषु दीव्यसि मरुद्भिरुदीर्यमाणा कदम्बिनीव परितस्फुटवारिबिन्दुः कादम्बिनीव परितस्फुटवारिबिन्दुः कादम्बिनीव परितस्फुटवारिबिन्दुः भासा स्वया भगवतो मणिपादरक्षे भासा स्वया भगवतो मणिपादरक्ष्ये आसा स्वया भगवतो मणिपादरक्षे मुक्तान्वितामरकतोपलपद्धितस्ते पद्धतिस्ते मुक्तान्वितामरकतोपलपद्धतिस्ते मुक्तान्वितामरकतोपलपद्धतिस्ते नित्यावगाहनसहं सकलस्य जन्तोः नित्यावगाहनसहं सकलस्य जन्तोः नित्यावगाहनसहं सकलस्य जन्तोः गङ्गान्वितं जनयतीव समुद्रमन्यम् गङ्गान्वितं जनयतीव समुद्रमन्यम् गङ्गान्वितं जनयतीव समुद्रमन्यम् सूर्यात्मजा हरिशिलामणिपङ्क्तिलक्ष्यात् सूर्यात्मजा हरिशिलामणिपङ्क्तिलक्ष्यात् सूर्यात्मजा हरिशिलामणिपङ्क्तिलक्ष्यात् त्वां नित्यमाश्रितवती मणिपादरक्षे त्वां नित्यमाश्रितवती मणिपादरक्षे त्वां नित्यमाश्रितवती मणिपादरक्षे आदौ जनार्दनपदे क्षणमात्रलग्नाम् आदौ जनार्दनपदे क्षणमात्रलग्नाम् आदौ जनार्दनपदे क्षणमात्रलग्नाम् आसन्नमौक्तिकरुचा हसतीव गङ्गाम् आसन्नमौक्तिकरुचा हसतीव गङ्गाम् आसन्नमौक्तिकरुचा हसतीव गङ्गाम् पर्यन्तसङ्घटितभासुरपद्मरागाः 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 मोदरभ्रमरकान्तिमुषस्त्वदीयाः पद्मोदरभ्रमरकान्तिमुषस्त्वदीयाः पद्मोदरभ्रमरकान्तिमुषस्त्वदीयाः त्वत्संशयेन चरणावनिशक्रनीलाः तत्संश्रयेण चरणावनिशक्रनीलाः त्वत्संश्रयेण चरणावनिशक्रनीलाः पीताम्बरेण पुरुषेण तुलां लभन्ते पीताम्बरेण पुरुषेण तुलां लभन्ते पीताम्बरेण पुरुषेण तुलां लभन्ते शङ्खे पदावनि सदा परिचिन्वती त्वम् शङ्खे पदावनि सदा परिचिन्वती त्वम् शङ्के पदावनि सदा परिचिन्वती त्वम् रङ्गेशितुश्चरणपङ्कजसौकुमार्यम् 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 अग्रे महोभिररुणोपलमौक्तिकानाम्
अग्रे महोभिररुणोपलमौक्तिकानाम् अग्रे महोभिररुणोपलमौक्तिकानाम् राज्यां विनिक्षिपसि पल्लव पुष्पपङ्क्तिम् राज्यां विनिक्षपसि पल्लवपुष्पपङ्क्तिम् राज्यां विनिक्षिपसि पल्लव पुष्पपङ्क्तिम् निर्गच्छता चरणरक्षिणि सरि नियमाना निर्गच्छता चरणरक्षिणि नीयमाना निर्गच्छता चरणरक्षिणि नीयमाना रङ्गेश्वरेण भवति रणदीक्षितेन रङ्गेश्वरेण भवति रणदीक्षितेन रङ्गेश्वरेण भवति रणदीक्षितेन सूते सुरारिसुभटी नयनाम्बुजाना सूते सुरारिसुभटी नयनाम्बुजानाम् सूते सुरारिसुभटी नयनाम्बुजानाम् ज्योत्स्नीं निशामिव सितासितरत्नभासा ज्योत्स्नीं निशामिव सितासितरत्नभासा ज्योत्स्नीं निशामिव सितासितरत्नभासा मरगतहरिताङ्गी मेदुरा पद्मरागैः मरकतहरिताङ्गी मेधुरा पद्मरागैः मरकतहरिताङ्गी मेदुरा पद्मरागैः अभिनवजलबिन्दुव्यक्तमुक्ता फलश्रीः अभिनवजलबिन्दुव्यक्तमुक्ता फलश्रीः अभिनवजलबिन्दुव्यक्तमुक्ता फलश्रीः कलयसि पदरक्षे कृष्णमेघप्रचारात् कलयसि पदरक्षे कृष्णमेघप्रचारात् कलयसि पदरक्षे कृष्णमेघप्रचारात् कनकसरिधनुषे शाद्वलं सेन्द्रगोपम् कनकसरिदनूपे शाद्वलं सेन्द्रगोपम् कनकसरिदनूपे शाद्वलं सेन्द्रगोपम् विरचितसुरसिन्धोर्विष्णुपादारविन्दात् विरचितसुरसिन्धो विष्णुपादारविन्दात् विरचितसुरसिन्धोर्विष्णुपादारविन्दात् समधिकमनुभावं पादुके दर्शयन्ती समधिकमनुभावं पादुके दर्शयन्ति समधिकमनुभावं पादुके दर्शयन्ती बलभिदुपलमुक्ता पद्मरागप्रकाशैः बलभिदुपलमुक्ता पद्मरागप्रकाशैः फलभिदुपलमुक्ता पद्मरागप्रकाशैः परिणमयसि नूनं प्राप्तशोणं प्रयागम् परिणमयसि नूनं प्राप्तशोणं प्रयागम् परिणमयसि नूनं प्राप्तशोणं प्रयागम् विविधमणिमयूकैर्व्यक्तपक्षां विचित्रैः विविधमणिमयोगैर्व्यक्तपक्षां विचित्रैः विविधमणिमयूखैर्व्यक्तपक्षां विचित्रैः दुहितुस्त्वां वेद्मि लीलाचकोरीम् जलनिधिदुहितुस्त्वां वेद्मि लीलाचकोरीम् जलनिधितुहितुस्त्वां वेद्मि लीलाचकोरीम् अनिशमविकलानां पादुके रङ्गभर्तुः अनिशमविकलानां पादुके रङ्गभर्तुः अनिशमविकला पादुके रङ्गभर्तुः चरणनखमणीनां चन्द्रिकामापिबन्तीम् चरणनखमणीनां चन्द्रिकामापिबन्तीम् चरणनखमणीनां चन्द्रिकामापिबन्तीम् चरणकमलसेवासङ्गिनां रङ्गभर्तुः चरणकमलसेवा सङ्गिनां रङ्गभर्तुः चरणकमलसेवा सङ्गिनां रङ्गभर्तुः विनयगरिमभाजां वर्जितैरातपत्रैः विनयगरिमभाजां वर्जितैरातपत्रैः विनयगरिमभाजां वर्जितैरातपत्रैः पुनरपि पदरक्षे पुष्यसि त्वं सुराणाम् पुनरपि पदरक्षे पुष्यसि त्वं सुराणाम्
पुनरपि पदरक्षे पुष्यसि त्वं सुराणाम् बहुविधमणिकान्त्या बर्हि पिञ्छातपत्रम् बहुविधमणिकान्त्या भर्हि पिञ्छातपत्रम् बहुविधमणिकान्त्या बर्हि पिञ्छातपत्रम् मरकतरुचिपत्रा मौक्तिकस्मेरपुष्पः मरकतरुचिपत्रा मौक्तिकस्मेरपुष्पा मरकतरुचिपत्रा मौक्तिकस्मेरपुष्पा स्फुटकिसलयशोभा भासुरैः पद्मरागैः स्फुटकिसलयशोभा भासुरैः पद्मरागैः स्फुटकिसलयशोभा भासुरैः पद्मरागैः फलमखिलमुदारा रङ्गनाथस्य पादे फलमखिलमुदारा रङ्गनाथस्य पादे फलमखिलमुदारा रङ्गनाथस्य पादे कलयति भवती नः कल्पवल्लीव काचित् कलयति भवती नः कल्पवल्लीव काचित् कलयसि भवती नः कल्पवल्लीव काचित् बहुमणिरुचिराङ्गीं रङ्गनाथस्य पादात् बहुमणिरुचिराङ्गीं रङ्गनाथस्य पादात् नचि ನರಸಿಂಹಪ್ರಸಾದ್ ಹೇಳಿ ಇಲ್ಲ ಮಾಮ. ಬಂದ್ರು बहुमणि रुचिरांगीं रंगनाथस्य पादान् निज शिरसि गिरीशो निक्षिपन् पादुके त्वाम् निज शिरसि गिरीशो निक्षिपन् पादुके त्वाम् निज शिरसि गिरीशो निक्षिपन् पादुके त्वाम् स्मरति ललितमन्तर्लालनीयं भवान्याः स्मरति ललितमन्तर्लालनीयं भवान्याः स्मरति ललितमन्तर्लालनीयं भवान्याः तरलघनकलापं षण्मुखस्यौपवाक्यम् तरलघनकलापं षण्मुखस्योपवाक्यम् सरलघनकलापं षण्मुखस्योपवाक्यम् विविधमणिसमुत्तैर्व्यक्तमापादयन्तीम् विविधमणिसमुत्थैर्व्यक्तमापादयन्तीम् विविधमणिसमुत्थैर्व्यक्तमापादयन्तीम् दिवसरजनिसन्ध्या योगपद्यं मयूखैः दिवसरजनिसन्ध्या योगपद्यं मयूखैः दिवसरजनिसन्ध्या यौकपद्यं मयूकैः उपनिषदुपगीतां पादुके रङ्गिणस्त्वाम् उपनिषदुपगीतां पादुके रङ्गिणस्त्वाम् उपनिषदुपगीतां पादुके रङ्गिणस्त्वाम् अघटितघटनार्हां शक्तिमालोचयामः अघटितघटनार्थं शक्तिमालोचयामः अघटितघटनार्हां शक्तिमालोचयामः सकलमिदमवन्ध्ये शासने स्थापयन्ति सकलमिदमवन्ध्ये शासने स्थापयन्ति सकलमिदमवन्ध्ये शासने स्थापयन्ति मुरमथनपदस्था मौक्तिकादिप्रकारा मुरमथनपदस्था मौक्तिकादिप्रकारा मुरमथनपदस्था मौक्तिकादिप्रकारा प्रकटयसि विशुद्धश्यामरक्तादिरूपान् प्रकटयसि विशुद्धश्यामरक्तादिरूपान् प्रकटयसि विशुद्धश्यामरक्तादिरूपान् फलपरिणतिभेदान् प्राणिनां पादुके त्वम् फलपरिणतिभेदान् प्राणिनां पादुके त्वम् फलपरिणतिभेदान् प्राणिनां पादुके त्वम् प्रदिशति मुदमक्ष्णो पादुके देहभाजाम् प्रदिशति मुदमक्ष्णो पादुके देहभाजाम् प्रदिशति मुदमक्ष्णो पादुके देहभाजाम्
शतमकमणिपङ्क्तिः शार्ङ्गिणस्तुल्यवर्णा शतमखमणिपङ्क्तिश्चाङ्गिणस्तुल्यवर्णा शतमखमणिपङ्क्तिं पङ्क्तिं इन्कद शतमखमणिपङ्क्तिः शार्ङ्गिणस्तुल्यवर्णा पङ्क्तिः शार्ङ्गी साक्षावत् भरतम् परिसरनिहितैस्ते पद्मरागप्रदीपैः परिसरनिहितैस्ते पद्मरागप्रदीपैः परिसरनिहितैस्ते पद्मरागप्रदीपैः घनतरपरिणद्धा कज्जलश्यामिकेव घनतरपरिणद्धा कज्जलश्यामिकेव घनतरपरिणद्धा कज्जलश्यामिकेव कलयापि हानिरहितेषु सदा कलयापि हानिरहितेषु सदा कलयापि हानिरहितेषु सदा तव मौक्तिकेषु परितः प्रथते तव मौक्तिकेषु परितः प्रथते तव मौक्तिकेषु परितः प्रथते उपरज्यमान हरिणङ्कतुला उपरज्यमालहरिणाङ्कतुला उपरज्यमानहरिणाङ्कतुला हरिपादुके हरिशिला महसा हरिपादुके हरिशिलामहसा हरिपादुके हरिशिलामनमासाम् मरगदपत्रलारुचिरविद्रुमपल्लविता मरकतपत्रलारुचिरविद्रुमपल्लविता मरकतपत्रला रुचिरविद्रुमपल्लविता पृथुतरमौक्तिकस्तबकिता निगमैः सुरभिः पृथुतरमौक्तिकस्तबकिता निगमैः सुरभिः पृथुतरमौक्तिकस्तबकिता निगमैः सुरभिः उपवनदेवतेव चरणावनिरङ्गपतेः उपवनदेवतेव चरणावनिरङ्गपतेः उपवनदेवतेव चरणावनिरङ्गपतेः अभिलषतो विहारमभिगम्य पदं स्पृशसि अभिलषतो विहारमभिगम्य पदं स्पृशसि अभिलषतो विहारमभिगम्य पदं स्पृशसि सदोत्तुङ्गे रङ्गक्षितिरमणपादप्रणयिनी सदोत्तुङ्गी रङ्गक्षितिरमणपादप्रणयिनी सदोत्तुङ्गे रङ्गक्षितिरमणपादप्रणयिनी त्वदालोके तत्तन्मणिकिरणसम्भेदकलुषे त्वदालोके तत्तन्मणिकिरणसम्भेदकलुषे तदालोके तत्तन्मणिकिरणसम्भेदकलुषे प्रतिस्रोत ಅಂದ್ರೆ ನದಿ ಸಮುದ್ರ ಸ್ರೋತಾನಾಮಧಿಪತಿಃ प्रतिस्रोतो वृत्त्या प्रथितरुचिभेदं न सहते प्रतिस्रोतो वृत्त्या प्रथितरुचिभेदं न सहते प्रतिस्रोतो वृत्त्या प्रथितरुचिभेदं न सहते नवाम्भस्वाच्छन्द्यं नमदमरकोटीरमकरः नवाम्भस्वाच्छन्द्यं नमदमरकोटीरमकरः नवाम्भस्वाच्छन्द्यं नमदमरकोटीरमकरः जनयसि पदावनित्वं जनयसि पदावनि त्वं जनयसि पदावनि त्वं मुक्ताशोणमणिशक्रनीलरुचा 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 नखरुचि सन्ततिरुचिराम् नखरुचि सन्ततिरुचिराम् नखरुचि सन्ततिरुचिराम् नन्दकनिस्त्रिं च सम्पदं शौरेः नन्दकनिस्त्रिंश सम्पदं शौरेः नन्दकनिस्त्रिंश सम्पदं शौरेः गौरत्नपद्धति श्रीरङ्गनाथ दिव्यचरणारविन्दो समर्पयामि श्रीरङ्गनाथ दिव्यमणिपादुकाभ्यां नमः इन्दहत्सेवोण
अथ सप्तदश पद्मरागपद्धति श्रीरङ्गनाथ दिव्यमणि पादुकाभ्यां नमः प्रपद्ये रङ्गनाथस्य पादुकां पद्मरागिणीम् प्रपद्ये रङ्गनाथस्य पादुकां पद्मरागिणीम् प्रपद्ये रङ्गनाथस्य पादुकां पद्मरागिणीम् ऐकनियतां तस्य पद्मवासामिवापराम् पदैकनियतां तस्य पद्मवासामिवापराम् पदैकनियतां तस्य पद्मवासामिवापराम् अतिवाङ्मनसं विचिन्त्य शौरेः अतिवाङ्मनसं विचिन्त्य शौरेः अतिवाङ्मनसं विचिन्त्य शौरेः पदरक्षे पदपद्मसौकुमार्यम् पदरक्षे पदपद्मसौकुमार्यम् पदरक्षे पदपद्मसौकुमार्यम् परिपुष्यसि पद्मरागभासा परिपुष्यसि पद्मरागभासा परिपुष्यसि पद्मरागभासा पदवीमाहितपल्लवामिव त्वम् पदवीम् आहितपल्लवामिव त्वम् पदवीमाहितपल्लवामिव त्वम् पदपल्लवसङ्गिभिः प्रदीप्तैः पदपल्लवसङ्गिभिः प्रदीप्तैः पदपल्लवसङ्गिभिः प्रदीप्तैः अधिकोल्लासिभिरम्ब पद्मरागैः अधिकोल्लासिभिरम्भ पद्मरागैः अधिकोल्लासिभिरम्बपद्मरागैः अनलेशयनं क्वचिन्मुरारेः अनलेशयनं क्वचिन्मुरारेः अनलेशयनं क्वचिन्मुरारेः अभिसंवादयसीव पादुके त्वम् अभिसंवादयसीव पादुके त्वम् अविसंवादयसीव पादुके त्वम् विवृणोति रङ्गपतिरत्नपादुके विवृणोति रङ्गवतिरत्नपादुके विवृणोति रङ्गपतिरत्नपादुके त्वयि पद्मरागमणिपद्धतिः शुभा त्वयि पद्मरागमणिपद्धतिः शुभा त्वयि पद्मरागमणिपद्धतिः शुभा निबिडोरुसङ्घटनपीडनक्षरत् निबिडोरुसङ्घटनपीडनक्षरते निबिडोरुसङ्घटनपीडनक्षरत् मधुकैटभक्षतज पङ्कवासनाम् मधुकैटभक्षतज पङ्कवासनाम् मधुकैटभक्षतज पङ्कवासना प्रतियन्ति रङ्गपतिपादुके जनाः प्रतियन्ति रङ्गपतिपादुके जनाः प्रतियन्ति रङ्गपतिपादुके जनाः तव पद्मरागमणिरश्मिसन्ततिम् तव पद्मरागमणिरश्मिसन्ततिम् तव पद्मरागमणिरश्मिसन्ततिम् पद्धतिमिद्र तेलुगु संकल्पं कोई अभिजग्मुषां त्वदनुभावखण्डितात् अभिजग्मुषां त्वदनुभावखण्डिताम् अभिजग्मुषान् त्वदनुभावखण्डितान् अघसञ्चयाद् विगलिताम् असृच्छटाम् अर्घसञ्चयाद्विगलिताम् असृक्षटाम् अघसञ्चयाद्विगलितामसृक्षटाम् पश्यन्ति रङ्गेश्वरपादुके त्वाम् पश्यन्ति रङ्गेश्वरपादुके त्वाम् पश्यन्ति रङ्गेश्वरपादुके त्वाम् पौराङ्गनाः स्पर्शितरागबन्धाम् पौराङ्गना स्पर्शितरागबन्धाम् पौराङ्गनास्पर्शितरागबन्धान् शृङ्गारयोनेज्वलनस्य दीप्तैः शृङ्गारयोने ज्वलनस्य दीप्तैः शृङ्गारयोनेर्ज्वलनस्य दीप्तैः अङ्गारजालैरिव पद्मरागैः अङ्गारजालैरिव पद्मरागैः अङ्गारजालैरिव पद्मरागैः अवैमि दोषापगमस्य हेतुम् अवैमि दोषापगमस्य हेतुम् अवैमि दोषापगमस्य हेतुम् तमोपहां संहृतपद्मरागाम् तमोपहां संहृतपद्मरागाम्
तमोपहां संभृतपद्मरागाम् अशेषवन्द्यां मणिपादुके त्वाम् अशेषवन्द्यां मणिपादुके त्वाम् अशेषवन्द्यां मणिपादुके त्वाम् रङ्गेश सूर्योदय पूर्वसन्ध्याम् रङ्गेश सूर्योदय पूर्वसन्ध्याम् रङ्गेश सूर्योदय पूर्वसन्ध्याम् अवाप्य पादावनिरङ्गभर्तुः अवाप्य पादावनिरङ्गभर्तुः अवाप्य पादावनिरङ्गभर्तुः पादाम्बुजे पल्लव संस्तराभाम् पादाम्बुजे पल्लव संस्तराभाम् पादाम्बुजे पल्लव संस्तराभाम् त्वत्पद्मरागद्युतयो भजन्ते त्वत्पद्मरागद्युतयो भजन्ते त्वत्पद्मरागद्युतयो भजन्ते कालानलत्वं कलुषाम्बुधेर्नः कालानलत्वं कलुषाम्भुर्देनः कालानलत्वं कलुषाम्बुधेर्नः निसर्गसिद्धं मणिपादरक्षे निसर्गसिद्धं मणिपादरक्षे निसर्गसिद्धं मणिपादरक्षे देवस्य रङ्गावसथ प्रियस्य देवस्य रङ्गावसथ प्रियस्य देवस्य रङ्गावसत प्रियस्य बालार्कवर्णाः परपद्मरागम् बालार्कवर्णा पदपद्मरागम् बालार्कवर्णाः पदपद्मरागम् त्वत्पद्मरागाः पुनरुक्तयन्ति तत्पादरागन्तिದೆ ಪಾದಲ್ಲ ಪದ್ಮರಾಗಾಹ ತ್ವತ್ಪದ್ಮರಾಗಾಹ ಇದು ಪದ್ಮರಾಗ ಪದ್ಧತಿ त्वत्पद्मरागा पुनरुक्तयन्ति त्वत्पद्मरागाः पुनरुक्तयन्ति ಅದೇನ ವಿಶ್ವಂ ಮಣಿಪಾದರಕ್ಷೆ पदेन विश्वं मणिपादरक्षे पदेन विश्वं मणिपादरक्षे ಪತ್ನ್ಯಾ ಸಮಂ ಪಾಲಯತೋ ಮುರಾರೇಃ पत्न्या समं पालयतो मुरारेः पत्न्या समं पालयतो मुरारेः ಯಶಃ ಪಯೋಧೌ ಪರಿಕಲ್ಪಯಂತಿ यशः पयोधौ परिकल्पयन्ति यशः पयोधौ परिकल्पयन्ति ಪ್ರವಾಳಶೋಭಾಂ ತವ ಪದ್ಮರಾಗಾಃ प्रवालशोभां तव पद्मरागाः प्रवालशोभां तव पद्मरागाः ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ ಕವಿತಾರ್ಕಿಕ ಸಿಂಹಾಯ ಕಲ್ಯಾಣ ಗುಣಶಾಲಿನೇ ಶ್ರೀಮತೆ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತ ಗುರವೇ ನಮಃ ಆದಿದ್ವಿಪ ಶಿರೋಭಂಗಂ ವೆಂಕಟನಾಥಾರ್ಯ ಸ್ಥಿರಂ ವಿಜಯನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ